మన పూజలు, యాత్రలు, పురాణాలు యూట్యూబ్ ఛానల్కి స్వాగతం అండి. ఈరోజు మాస కళ్యాణం జరుగుతుంది. స్వామి గుళ్ళో మాస కళ్యాణం జరుగుతుంది. తేదీ 22 జూన్ 2024. అందరూ తెలిపించి ఆశీర్వచనాలు పొందాలి. మాస కళ్యాణ మహోత్సవారాధనకర్మణి మహిళ పరిజన పరిచ్ఛదాన్వితం స్వాత్మానం స్వయమేవ ప్రజంకాయోపక్రమతే. ఓం భగవాన్ పవిత్రహోమాసుదేవం పాదో పవిత్రహోమ పాదోదకం భగవన్ పుణ్యాహం భవంతో ప్రబంధోహం ధీమహి ధియో నః ప్రచోదయాత్. येनाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्. ॐ एकपदे द्विपदे चतुष्पद्यपदे सहृदयसे नमस्ते गुरुयाय रघुराय पदाय नमोऽस्ते सावधमा प्रापद एषदा परा प्रकृतिः एष तत्परं ब्रह्मा एष तत्परं सर्वज्ञ सर्वेश्वर सर्वदर्शी सर्वदर्शी स्वात्मा समाराधयन् अन्यो नादन्तः विवर्भयः निर्दोषः निर्विष्टः भगवान् दीर्घायुरस्तः दीर्घायुष्यं भगवान् वासुदेवः करोति शिवं पानीयमस्य शिवं पानीयं भगवान् वासुदेवः करोति रक्षतं दास्तु अक्षतपरामङ्गलं भगवान् वासुदेवः करोति सोमनस्य वत्सं भगवान् वासुदेवः करोति भगवान् वासुदेवः वर्धता संघर्षणो वर्धता भगवान् प्रजन्ना वर्धता भगवान् वृद्धो भगवान् पुरुषो वर्धता भगवान् सत्यो वर्धता भगवान् अक्षता वर्धता भगवान् अनन्तो भगवान् वासुदेवः प्रियता प्रियता भगवान् प्रजन्नः प्रियता भगवान् पृथक् प्रियता भगवान् पुरुषः प्रियता भगवान् सत्यः प्रियता भगवान् अक्षतः प्रियता भगवान् अनन्तः प्रियता भगवान् वासुदेवस्यां दृष्ट्वा भगवान् संकर्षणस्य भगवान् प्रजन्नस्यां दृष्ट्वा भगवान् सस्यां दृष्ट्वा भगवान् पुरुषस्यां दृष्ट्वा सत्यस्यां भगवान् क्षुरस्यां दृष्ट्वा सस्यां दृष्ट्वा यद्वा सुखं प्राणवादये सुषुधयस्तवादेव वासुदेव सुषुधये संकर्षणसुधयस्त प्रजन्नस्यासुधये अनिरुद्ध केवन्नारायणस्तथा माधवसुधये गोविन्दसुधये तथा सिद्धये विष्णुरत्वास्तु सिद्धये त्रिविक्रमा वामनस्य श्रीधरश्चास्तुद्धये ऋषिकेशपद्मनाभशुद्धये त्रिजगत्पतिहे दामोदरसुद्धये सवर्धनाभो सरुद्धये पुरोनन्दसुधयात्मासुद्धये मन्दोदरः विद्याविदेवः कपिलवरिष्ठरूपो सुसिद्धये एहवेगायनं प्रोक्तमुन्याहं दीक्षितोत्तमये स्वादयद्वदृष्टमात्मानं प्रोक्षये पुरा सुदिवादयद्वापुरयुधा सङ्कल्पश्रीभूलीलासुरेवरे प्रसन्नवेङ्कटेश्वरस्वामिनः कृपया मासकल्याण महोत्सवानाथगरुणपुण्याहं भवन्ता प्रबन्धो पुण्याहं कर्मणोऽस्तु नक्षत्रं तद्वोत्रं गीतापदिशं तथा मे सूर्य उदेति अतः नक्षत्रवीरे यावत् सूर्योगच्छेत् यतोगण्यं पश्येत् तावत् कृते निर्जारे स्यात् पुण्याः एव कुरुते यथा सङ्कल्पश्रीभूलीलासुरेवरे प्रसन्नवेङ्कटेश्वरस्वामिनः कृपया मासकल्याण महोत्सवानाथगरुणे स्वस्ति भवन्ता प्रबन्धानि स्वस्ति कर्मणे स्वस्ति कर्मणे स्वस्ति स्वस्ति इन्द्रावृतश्रवाः पूषा विश्ववेदा साक्षो हरिष्ठनेमिः बृहस्पतिर्दधोरुधा सङ्कल्पश्रीभूलीलासुरेवरे प्रसन्नवेङ्कटेश्वरस्वामिनः मासकल्याण महोत्सवानाथगरुणे वृद्धिं भवन्ता प्रबन्धो कर्मरुध्यतास्महव्येनवसोपसद्या सन्देहं मित्रधेयन्नो राधामभिषावर्धयन्तः देवेन शरदस्य वीराः भुवः ममः जनाः तपः ओं सत्यं ॐ हिरण्यवर्णासुदयः पावकायासु जातः कस्य भव्यास्विन्द्रः या गर्भन्धरे विरूपात्ताना पश्युद्यो न भवन्तु साकं राजा वर्णाय मध्ये सस्यावदेव पश्यं जनाना या पावकास्ताना पश्युद्यो न भवन्तु देवादिवन्दन्ति रक्षय्यां दरक्ष्याहुदा भवन्ति पृथिवीं पयसोन्दन्ति शुक्रास्ताना पश्युद्यो न भवन्तु नमाचक्षुषा तस्य रामशिवया तरोपस्पृशलब्धं मे भागम् अग्निगं प्रपृष्टो मे भूमि वर्षो बलमो ज्योतिभक्ता ॐ येन देवाः पवित्रेण आत्मानं पुनदे सदा येन सहस्रधारेण मान्यः
पुनन्तमा राजावक्यं पवित्रं शिरोद्यानगं हिरण्मयं तेन ब्रह्मविदावयं ब्रह्म पुनीमहे तुमेति सहमा पुनाद सस्यावरणसमीच्य राजा प्रभुराभिः पुनादमा वेदामूर्तिं जापुनादो दक्षय्यो रावणेमहे यज्ञाय संयज्ञपतये सद्गिरस्पुरमानुषेभ्यः पञ्जिकातुभेश्वरन्नस्तद्विपदे चतुष्पदे ॐ शान्ति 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 ॐ सहना भवतु भुनक्तु सह वीर्यं करवावहै अस्मिनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः सर्वस्तादर्थान् गृहीत्वादान् कर्गमविन्यस्य साक्षादर्गमात्रं कर्गमामपार्श्वेन न्यस्य नरकजलं नरकजले सिञ्जन् ॐ मघस्यां धीरस्य तुष्टिरस्य पुष्टिरस्य वृद्धिरस्य आरोग्यमस्य आयुष्यमस्य आरोग्यमस्य धनधान्यभरस्य ऐशान्यां बहिर्देशेनिष्टनिधनमस्य आर्येयावित्तापं तत्रविहरमस्य सर्वा सम्बलस्य सर्वाशोभनमस्य हरिवर्गर्गोदकेन संयोग्य ॐ शतधारकं सहस्रधारमविधारमच्चित्रमन्तमक्षयं परमं पवित्रं भगवान् वासुदेवः पुनातो आनादिवेशानि सहोरेण्यनाशिनाराते विधानमस्य मधुसूदनायागं प्राभिमानं परिरक्षयं प्राच्यां दिशि वासुदेवो मार्धयतात् यां सङ्कर्षणो मार्जयतात् प्रेत्यादि प्रद्युम्नो मार्जयतात् सन्दृद्धो मार्जयतात् ऊर्ध्वेन गदाधरो महापुरुषो मार्जयतात् अक्षता इन् द फ्लवर्स इत्येव श्रीवैष्णवेभ्यः नानागोत्रेभ्यः नानानामभ्यः वासुदेव पुण्याः वाचन यजमानस्य मनसोत्साह परमहिरण्यं दुग्धमहं सम्प्रदते नमः आफ्टर द वाटर यू मीट द प्लेट दुग्धमहं सम्प्रदते नमः లేట్గా వస్తారు తినేసే చేస్తారు प्रार्थ्या पुष्पाञ्जलिं समर्प्य ॐ राधारविन्द्रविदारविन्द्रवं हवे हवेति हवगं भूरविन्द्रं भुवेन शक्नं पुरुहोकमिन्द्रस्य स्वस्ति नामभवाघान्द्रः सृष्टदले निर्मलाद्यष्टशक्तिरामाहयेत् ॐ विमलायै नमः ॐ कमलायै नमः ॐ उत्कर्षिण्यै नमः ॐ क्रियायै नमः ॐ कीर्त्यै नमः ॐ लक्ष्मी नमः ॐ कृत्यै नमः ॐ विष्णे नमः प्रसिद्धं चादयसानस्य दक्षिणे वदे निर्मलावं नभिषुप्तसेदना ततः देवाय दिवात्यादिप्रियानि दध्यात् पुरोक्तवं विशेषं विशिष्टाय पश्यां भूतो श्रीभुनिरासमेन्द्रे प्रसन्नवेङ्कटेश्वरस्वामिनः माधव्यामहोत्सवानाभिरक्रमणे कौलपूजां च करिष्ये श्रीसङ्कल्प्याम् ॐ कौलदेवताभ्यो नमः ॐ श्रीं श्रियै नमः
ध्यानं समर्पयामि आवाहयामि आवाहयताभ्यो नमः प्रणामात् स्वागता प्रतिमा स्थापना अभिषेकमुद्रा प्रदर्शया हृदयाय नमः शरदे स्वाहा जिगाय वर्ज समजाय हम नेत्राभ्याम विषड अस्त्राय भट मुद्रां प्रदर्शयेत् परमारमुद्रा प्रदर्शयेत् ओम हिरण्यवर्णां हरिणीं सुवर्णरजस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गावस्त्वं पुरुषानहम् अश्वपूर्वामृतमध्यामस्ति नाथ प्रबोधिनीं श्रियं देवीमुपःपर्ये श्रीर्मा देवी जुषताम् तां च स्मितां हिरण्यप्राकारामात्र वदन्तीं वृत्तां दर्पयन्तीं पद्मे स्थितां भक्तवर्णा तामिहोपःपर्ये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजिष्टामुदारां तां पद्मिने मेघरणमहं प्रपद्ये लक्ष्मीर्मेण स्यतां द्वां ऋणे आदित्यवर्णेन वसोरिजातो वनस्पतिस्थो वृक्षोपतिमः तस्य फलानिदमुसानिदं ब्रह्मायान्तरायाश्च बाह्याः लक्ष्मीः उपैतुमां देवतरः कीर्तिश्चमनिनाथः प्रागर्भूतोऽस्मि रात्रेऽस्मिन् कीर्तिमृद्धिं ददात मे सिद्धिवासां मरां ज्येष्ठां लक्ष्मीं नाथयाम्यहम् अभूतोधमुं भिञ्ज सर्वां निर्युगमे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टाङ्गरीहिणीम् ईश्वरीं सर्वभूतानां तामिहोपःपर्ये श्रियं मनसः काममाकोपिं वादस्फुर्यमजीमहे पशूनां रोगवर्णस्य मयिष्टे श्रियतां यशः अर्धमेन प्रजाभूतामयि सम्भवगर्भम प्रियं वासय मे कुले मातरं पद्ममालिनीम् आपश्रियन्तस्निग्धानलिग्लीकमदमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यःकरणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वाः यस्यं पुरुषानहम् पद्मप्रिये पद्मने पद्महस्ते पद्मालये पद्मलाय दाक्षे विश्वप्रिये विश्वमनानुकूले त्वत्पादपद्मं मयि सन्निधत्वा श्रिये यागस्त्रिया निर्यायस्त्रियं वयाजनदृग्घाददात प्रियं वरानामृतमायनामसंहरणविदानगरज्ञान श्रिये वैनन्दस्त्रिया मातधादेजावशक्तब्दं सन्धत्तं सन्धेयते तया पशुभिः ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् मंगलनीलादीपं सन्दर्शयामि लक्ष्मीमय्या की अलया ध्यानवाहनशोषकवर्य आवादेवताभ्यो नमः सुप्रीताः सुप्रसन्नाः वरदा भवन्तु अपराधमन्त्राणि पठित्वा ॐ नमो भगवते अनन्ताय सहस्रशीर्षाय स्वयं दक्षिणवदानवधायै श्रीशोभपर्यङ्गाय गरुडवाहनाय वासुदेवाय नमः पीतवासुदे अङ्गाभ्यामरज्यम्नारेऽध्यायब्दो संराहनसिंहवामनविक्रमः राम राम कृष्णवरप्रजनमास्तुते आगुरवैद्ययज्ञाभिगोभूरविशालसिद्धयोगिने हागिने ब्रह्मराक्षसा विनायका पूर्वनादेवते स्कन्दपरोपग्रहनक्षत्रग्रहानन्याश्च महाग्रहान् अनहनादहरः प्रचवचामतवता सवसपापातय पातयाख्यादाख्यादभानुगृहाणाविशाविषध्वंसय ध्वंसय त्रासय त्रासय द्रुभ्यद्रुभ्यक्रेण गदया पत्रेण भरस्ये गुणान् सहस्राणा सर्वमुख्यग्रहणायुधवाहोदयविजया अनन्तापराजिता सहस्रणेत्रा प्रतिबल प्रतिबल ज्वल ज्वल विश्वरूपमधुसूदन महापुरुष वैकुण्ठ नारायण पद्मनाभविशेष सर्वभूतवशीकरण सिद्धगदा सर्वनागप्रवर्तन सर्वाचरोत्सादन सर्वदेव महेश्वर सर्वग्रह निवारण सर्वयन्त्रप्रबन्धन सर्वदुःखप्रशमन सर्वगुणविनाशन सर्वमङ्गलमोक्षण सर्वभूतनमस्कृत सर्वभूतापदर्शनजना नमस्ते रक्षास्ति प्राणे विश्वे तादेन मन्त्रेण बद्धेयात् नक्षत्रवृद्धवृष्णियं कृष्णो भौजपदिनमुग्रवीणं यन्द्रस्तोमेन वञ्जविषेण मध्यमिदं वासेन सगरेण रक्षा
इन्द्रस्तोमेन मध्यरसेन मध्यमिदं वातेन सगरेण रक्षाबन्धनमुहूर्तशुभमुहूर्त अस्तु। ॐ वेङ्कटेश भगवान् की गोविन्द। ॐ बृहत्सामक्षत्रवृद्धविष्णयम् कृष्णभोजसवितमुग्रवीरम् इन्द्रस्तोमेन मञ्जरसेन मध्यमिदं वातेन सगरेण रक्षाबन्धनमुहूर्त शुभमुहूर्त अस्तु।
परमं पवित्रं प्रजापतेर्यत्सहजं पुरस्तात् आयुष्यमग्रियं प्रतिमञ्चमुक्तं यज्ञोपवीतं बलमस्तु तेजः ॐ यज्ञोपवीतं परमं पवित्रं प्रजापतेर्यत्सहजं पुरस्तात् आयुष्यमग्रियं प्रतिमञ्चमुक्तं यज्ञोपवीतं बलमस्तु तेजः गोविंद गोविंद यज्ञोपवीतधारणमोऽर्थस्तु भवोऽर्थस्तु ॐ विष्णोर्नगं वेद्यानि प्रवादय्यः पार्थिवानगमेरजागं श्रियास्तभायरुत्तरगं संविचक्रमाणस्त्रेधोरुगाय विष्णारुगारमधिविष्णाः कृष्णमधिविष्णास्तत्रेऽस्त शिरमधिविष्णाः भवमधि वैष्णवमधि विष्णवे त्वा ते कन्यावरणार्थं कन्यादातारं गत्वा प्रवते शाकाध्यायिने अच्युतपरब्रह्मणे आदिनारायणाय अचिन्त्या दिव्यात्मनित्ययत्वस्वभावलावण्यमयामृतोदये अक्षरगोत्रोद्भवाय अखिलाण्डकोटिब्रह्माण्डनायकाय तत्त्वातीताय सकलनिष्कलङ्कस्वरूपाय सुरासुरार्जितपालपद्मयुगलाय अखिललोकान्नतपवित्राय आर्तत्राणपरायणाय परव्यूहविभवान्तर्यामि अर्चावतारस्वरूपिणे परे परब्रह्मशर्मणोनत्रे अध्यायिने अच्युतपरब्रह्मणे आदिनारायणाय अचिन्त्या दिव्यात्मनित्ययौवनस्वभावलावण्यमयामृतोदये अच्युतगोत्रोद्भवाय अखिलाण्डकोटिब्रह्माण्डनायकाय तत्त्वातीताय सकलनिष्कलङ्कस्वरूपाय सुरासुरार्जितपादपद्मयुगलाय अखिललोकोन्नतपवित्राय आर्तत्राणपरायणाय परव्यूहविभवान्तर्यामि अर्चावतारस्वरूपिणे युहे वासुदेवधर्मणः पुत्राय अनन्तवेदशाखाध्यायिने अच्युतपरब्रह्मणे आदिनारायणाय अचिन्त्या विद्यात्मनित्ययौवनस्वभावलावण्यमयामृतोदये अच्युतगोत्रोद्भवाय अखिलाण्डकोटिब्रह्माण्डनायकाय तत्त्वातीताय सकलनिष्कलङ्कस्वरूपाय सुरासुरार्जितपादपद्मयुगलाय अखिलोकोन्नतपवित्राय आर्तत्राणपरायणाय परव्यूहविभवान्तर्यामि अर्चावतारस्वरूपिणे विभवे वासुदेवधर्मणः पुत्राय अनन्तवेदशाखाध्यायिने अच्युतपरब्रह्मणे आदिनारायणाय अचिन्त्या दिव्यात्मनित्ययौवनस्वभावलावण्यमयामृतोदये अच्युतगोत्रोद्भवाय अखिलाण्डकोटिब्रह्माण्डनायकाय तत्त्वातीताय सकलनिष्कलङ्कस्वरूपाय सुरासुरार्जितपादपद्मयुगलाय अखिललोकोन्नतपवित्राय आर्तत्राणपरायणाय परव्यूहविभवान्तर्यामि अर्चावतारस्वरूपिणे अर्चावतारे श्री प्रसन्नवेङ्कटेश्वरस्वामिने कन्याभ्युदयवराय नमस्कारं and repeat this. Prunetvam mhe mahe ahodasyami sadah bhagavat samimam gacchā pravade yadutsagarparyantam lokamhanebhyah shubham bhavate शाखाध्यायिनीं सौभाग्यविश्वम्भरां त्रयावधेयप्रबलान्विता सौभाग्यगोत्रोद्भवीं विश्वम्भरशर्मणोनत्रीं चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु चिदर्वेदशाखाध्यायिनीं सौभाग्यविश्वम्भरां त्रयावधेयप्रबलान्विता सौभाग्यगोत्रोद्भवीं रत्नाकरशर्मणः पौत्रीं चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु चिदर्वेदशाखाध्यायिनीं सौभाग्यविश्वम्भरां त्रयावधेयप्रबलान्विता सौभाग्यगोत्रोद्भवीं क्षीरार्णवशर्मणः पुत्रीं चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु चिदर्वेदशाखाध्यायिनीं सौभाग्यविश्वम्भरां
विश्वम्भरान्द्रयार्हूय प्रवरान्विता सौभाग्यगोत्रोद्भवीम् श्रीनीलादेवीनाम्नीं साक्षात् लक्ष्मीं वरार्थिनीं कन्याम् ततः भूदेवी प्रवरः चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतो चतुर्वेदशाखाध्यायिनीं वसुन्धरस्थिरभरत्रयार्हूय प्रवरान्विता लावण्यगोत्रोद्भवीम् विपुलशर्मणो नप्रीं चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतो चतुर्वेदशाखाध्यायिनीं वसुन्धरस्थिरभरत्रयार्हूय प्रवरान्विता लावण्यगोत्रोद्भवीं वक्वरशर्मणः पौत्रीं चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतो चतुर्वेदशाखाध्यायिनीं वसुन्धरस्थिरभरत्रयार्हूय प्रवरान्विता लावण्यगोत्रोद्भवीं काश्यपशर्मणः सङ्कल्पपुत्रीं चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतो चतुर्वेदशाखाध्यायिनीं वसुन्धरस्थिरभरत्रयार्हूय प्रवरान्विता लावण्यगोत्रोद्भवीं प्रकृत्यं स्वरूपात् धनधान्यप्रदां भूदेवीनाम्नीम् इमां कन्याम् ततः यशस्कारवलि च आशीर्वादं कुर्यात् ॐ साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारणेश्वरं राज्यं महाराजमाधिपत्यमयम् ॐ निशस्कारं बलावन्तं प्रभुत्वं तमेव राजाधिपतिर्बभूव शृङ्गेरनागाशुभङ्गल्यो आततं दीर्घमायुः ततः अवदाय आसनार्थमनिवक्रगूर्जं दद्यात् अयं देविष्टरः ततः प्रदद्विष्णुनि पादप्रक्षालनं कुर्यात् ॐ प्रदद्विष्णस्तवते वीर्याय प्रयोनमेनः कुतरोगिरिष्टाः यस्यार्षपृषविक्रमणेष अधिक्षयन्ति भुवनानि विश्वा ॐ नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिविरामवाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटिवधारिणे नमः ॐ सन्नो देवीरविष्टयामो भवन्तु संयोरविश्वावन्तुनः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् शम्भद्वारां दुराधीशां नित्यपुष्टाङ्गरीषिणीं ईश्वरीं सर्वभूतानां दामिहोमः अर्चन प्रियमेवासो अर्चदान् अर्चन्तवप्रदा सुतपुरन्न विश्वर्चदान् अर्चन प्रार्थता अधमधुवर्गं दधिमधुसं विश्वम् स्वर्णपात्रे निधाय पवित्रद्वयं विन्यस्य दधिमवेन्तु भवी अभिवादे विमधो अभिमन्त्रियावन्नभिक्रामन्न अगारसन्तुष्टारस्य नादिनः प्रभिनामभागरप्रणाय वंशितारहित ॐ मधवादारदाय देवधत्वः पाधेन संयोगदेः सभनस्तमदोषमधवत्तार्भिवकुण्टकः पदभ्योरत्तनः पुरा पदुतान्नावनस्तमधुमानन्दस्य सूर्यः पादीर्घावो भवन्तु नः मधु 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 अमृताभिधानमसि पुनः
वस्त्राणि वस्त्राणि दद्यात् गोविंद गोविंद ओम इवं वस्त्रापे वसावसाक्षे शिवरक्षिद्रावन्तवो सर्गाः अवाकृतमृदान विश्वामित्रावरुणासचेते ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ओम महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ततः सिद्धवन्नवित्युक्ताः सर्वदैवज्ञाः घटिकागतयन्त्रेण मुहूर्तं सम्यगवमरोह्य रात्रौ नक्षत्रमार्गमरोह्य मध्ये यवनिकां निधाय लोकाचारक्रमेण मङ्गलाष्टकानि पठेत् तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मी तदेव दैविकं स्वरामे सावधाना सुमुहूर्ते सावधाना सुलग्ने श्रीलक्ष्मीनारायणध्याना सावधाना श्रीकान्ता कुलकुम्भकुङ्कुमकरे श्रीपाञ्चरार्चार्चिता विस्वक्षेण विभूषण प्रकृतिभिर्भक्तैस्तदा सेवितः अन्ना भगवान् पुराणपुरुषः कुर्यात्मदा मङ्गलम् सावधाना सावधाना सुलग्ने सावधाना श्रीलक्ष्मीनारायणध्यानधाना वसुमती रामा जगद्रक्षणी कल्याणी सकलेश्वरी सरसिजा भाग्यानुसन्धायिनी सौभाग्ये विमलेश्वरी विमलनी नारायणी श्रीपदी आयान्न भगवान् पुराणपुरुषः कुर्यात् सदा मङ्गलम् सावधाना सुमुहूर्ते सुलग्ने सावधाना श्रीलक्ष्मीनारायणध्याना सावधाना श्रीरङ्गे गरुडाचलेञ्जलिगिरो सिंहाचले मन्दिरे वैकुण्ठे कनकाचले विगिरो नारायणाख्याचले लोकालोकमाचले सनिधरो पुण्याचलेश्वाश्रयः कायान्न भगवान् पुराणपुरुषः कुर्यात् सदा मङ्गलम् सावधाना सुमुहूर्ते सावधाना सुलग्ने सावधाना श्रीलक्ष्मीनारायणध्याना सावधाना प्राकारान्तरहेमरत्नरतिभिर्ज्वाज्वल्यमानो हरिः नित्यं नित्यमहोत्सवं बहुविधं मादञ्जवत्सोक्षवं सम्प्राप्तो भगवान् पुराणपुरुषः कुर्यात् सदा मङ्गलम् सावधाना सुमुहूर्ते सुलग्ने सावधाना श्रीलक्ष्मीनारायणध्याना सावधाना कष्टपनो करोणगमनः कुब्जो महाभार्गवो रामो यादवनायको बलदः श्रीकृष्णकल्पान्वयः लोकानां परिपालनाय धनभृत्येवो जगद्रक्षकः आयान्न भगवान् पुराणपुरुषः कुर्यात् सदा मङ्गलम् सावधाना सुमुहूर्ते
विश्वक्षेरविभीषणश्च हनुमैनदेयादयः एतैर्भागवतोत्तमैः प्रतिदिनं संस्तूयमानः सबः पायान्न भगवान् पुराणपुरुषः कुर्यात् सदा मङ्गलम् सावधानास्तु मुहूर्ते सावास्तु लग्ने प्रधानाः श्रीलक्ष्मीनारायणध्यानम् सावधानाः श्रीरामानुजभट्टरार्य षडगोपानन्दघना श्रीसौदर्शनपाञ्चजन्य भरताचार्यै सदा वैष्णवैः एतैर्भागवतोत्तमैरनुदिनं संसेव्यमानः सदा न भगवान् पुराणपुरुषः कुर्यात् सदा मङ्गलम् सावधानास्तु मुहूर्ते सावधानास्तु लग्ने सावधानाः श्रीलक्ष्मीनारायण सावधानाः पुराणसारविभवः श्रीपाञ्चरात्रागमैः शास्त्राणामधिके समस्तबलदैः श्रीवैष्णवे शाश्वतः भक्तैर्भागवतोत्तमैः प्रतिदिनं संसेव्यमानो हरिः पायान्न भगवान् पुराणपुरुषः कुर्यात् सदा मङ्गलम् सावधानास्तु मुहूर्ते सावधानास्तु लग्ने सावधानाः श्रीलक्ष्मीनारायणध्यानम् सावधानाः अधकन्याभालसमये महासङ्कल्पवदनं कुर्यात् श्रीवदादिनारायणम् असिन्ध्या पर्वतशक्त्या महाजलोपमध्ये परिभ्रममानानाम् अनेककोटिब्रह्माण्डानामेकदमे अव्यक्तप्रकृतिरादहङ्कारादाशवायुरन्यपृथिव्यावरणैः सप्तभिरावृते अस्मिन् महति ब्रह्माण्डकरण्डमण्डले आधारशक्ति श्रीवराह कूर्मानन्द ऐरावताद्यष्टदिक्परिप्रतिष्ठितस्य अतलवितलसुतलनलातलरसातलमहातलपातालानि सप्तलोकानामुपरिमले प्रतिलोमेन भूलोकभुवर्लोकसुवर्लोकमहर्लोकजनलोकलपोलोक सप्तकानामतो भागे महानालायमालफणिराजराजशेषस्य सहस्रफलामण्डलमण्डिते ऐरावतपुण्डरीकवामनकुमुदाञ्जनपुष्पगन्धसार्वप्रदीकाख्य अष्टदिग्धन्तिमण्डाबलडोम् दम्भिते लोकालोकासलपदयुते लवनेक्षुसुराकल्पितभिक्षीरसिद्धोदकार्णवैः परिहिते जम्बोप्लक्षकुसप्राङ्गसाङ्गसान्मलपुष्पराख्य सप्तदीपैरावृते अमरावती भोमती रैवती सिद्धवती साध्यवती गान्धर्ववत्यारावती प्रभृते पुण्यभक्तनैः प्रकाशिते इन्द्राण्यमनैरतवरुणवायुकुबेर ईशानाद्यष्टदिक्पालकैः पालिते लोकालोकपर्वतैरावृते माहेन्द्रमलयसहस्रशक्तिवद्हिमवत्वृक्षवद्युञ्जपर्यापागे सप्तकुलाग्रैः मलङ्गहिरण्यशृङ्गमाल्यवत्किष्किन्धरुष्य शृङ्गाख्य पञ्चदशपर्वतैश्चाधिष्ठिते अङ्गवङ्गकलिङ्गकाश्मीरकाम्भोजसौवीरसौराष्ट्र महाराष्ट्रमहमालवनेपालकेरलचोलकान्त्यागौलमलयाल सिंहलप्रवेद्राविडकर्णाटनाडकरायमानाडमान्यवृन्दाङ्ग्रहोर्णाशार्ग विदर्भविदेहबाह्यकबर्भयकेकयरोसलकुण्डलकिरातशूरसेनसेवनकिहरगौण्ड मत्स्यमध्वपार्श्वगोचरैर्बालाद्यसाल्वच्छेदसुन्दप्रगतिविविधदेशभाषाभिविकालैः पालिते गङ्गागोदरी नर्मदा यमुना सरस्वती कृष्णवेणे बहुधा भीमरते तुङ्गभद्रारेण वामलापहारिणे कावेरी प्रमाला ताम्रवर्णी विशोकाकौशकी गण्डकी वशित्रजा वसिष्ठा प्रवराकाशिनी सरय्यो सर्वपापाः कुशावती पर्जुने गरुडौ यज्ञदा प्रणीदात्यनेका पवित्रते अयोध्या मधुरा माया काशी
कांक्षेवंतिका पुरे द्वारवती प्रभुदे पुण्यभक्तने विराजिते इंद्रमसेनताम्रगभिस्यागम्भरवदान भारताख्यनववर्षैरधिष्ठिते प्रत्येकं नवसहस्रयोजनैर्विस्तारे भारतकिम्बरशैलापदगरपत्रहस्तधरमनगमनहरणकेतुलावगनावगनवखण्डमण्डिते दण्डकविद्याधर्मकपदरिकारंशामहदेवकारकाभ्यरम्यायुते महासरोरुहाकारे पञ्चाशत्कोटिविस्तीर्णभूमण्डले लक्षयोजनविस्तीर्णचन्द्रयोगीवे सुमेरुनिषदहेमगोरहिमाचलानां हरिवर्षकिम्बरुषवर्षयोश्च दक्षिणे श्वेतबन्धमलयाचलयोरुत्तरे सहस्रयोजनविस्तृते आफ्रिकाखण्डे प्रजापतिक्षेत्रे कर्मभूमौ अयोध्या काशी कुरुक्षेत्रगया प्रयाग काञ्ची श्रीरङ्ग श्रीवेङ्कटाचलानि पुण्यक्षेत्रैः गंगा गौतमी सरयू नर्मदाज पुण्यनदी विष्टविराजिते नवभूमभ्यरेकायाः पूर्वदिग्भागे भूत्वविश्वभूतपरिमितस्य द्वात्रिंशत्सहस्रयोजनमूर्तिविस्तारमेरादक्षिणदिग्भागे श्रीभूमिदारण्यका संश्लेषणाक्रान्तावीरस्तराम्बोज भद्रावलीलाधिदोरस्य नारायणस्य नाभिसरोदेविराजमानस्य ब्रह्मणहारयुक्तस्य भृगुकुलस्य बलः प्रत्यङ्गितोरपरिक्षेत्र दक्षवशिष्टाख्याहरब्रह्मणः तेषां मध्ये कारणब्रह्मण परमायुर्वर्षसदन्तरधेयाते प्रथमवर्षे प्रथममासे प्रथमपक्षे प्रथमदिवसे प्रहणद्वितीये तृतीये मुहूर्ते घटिकादिक्रान्तिद्विचत्वारं सर्वविहतयाः पार्थिवकल्पकूर्मकल्प ब्रह्मकल्पकल्पवरामदिवेदवाराः कल्पे स्वायम्भुवस्वारोचिष औत्तमकामसरैव ददाक्षवैव सुदसावर्णे दाक्षब्रह्मरौद्रधार्म्यरौच्य भौम्यादे चतुर्दशमन्वन्तरेश सप्तमेवैवस्वन्वन्तरे मत्स्यकूर्मवराह नारसिंहवामन भार्गवराघ कृष्णबौद्धगल्गिलसावतारेश बौद्धावतारे अष्टाविंशतितमे महायुगे सप्तदशलक्षाष्टाविंशतिसहस्रवर्षे कृतयुगे याते द्वादशलक्षाषण्वतिसहस्रवर्षे त्रेतायुगे याते अष्टलक्षादिविषष्टिसहस्रवर्षे द्वापरयुगे याते चतुर्लक्षाद्वात्रिंशत्सहस्रवर्षे कलियुगे प्रथमपादे युधिष्ठिरविक्रमार्कशालिवाहनविजयाभिनन्दन तृतीये शालिवाहनसखे अस्मिन् वर्तमानव्यावहारिकचान्द्रमानेन श्रीप्रभवाषष्टिसंवत्सराणां मध्ये क्रोधिनाम संवत्सर उत्तरायणे ग्रीष्म ऋतौ ज्येष्ठमासे कृष्णपक्षे प्रतिपद्यां शुभतिथौ वासरस्तु वासरः स्थिरवासरे शुभवासरे शुभनक्षत्र शुभयोग शुभकरण एवं गुणविशेषणविशिष्टायां अस्यां शुभतिथौ. Now we tell the Sankalpam, all of you please repeat it. मम अनादि अविद्या वासनया प्रवर्तमाने अस्मिन् संसारचक्रे नानायोनिषु जनित्वा केनापि भाग्याशेषेण मनुष्य जन्म प्राप्तवतः मम जन्म प्रभृति तत् क्षणपर्यन्तं नवविधान महापातक उपपातक आदीना सद्यः अपनोदनद्वारा श्रीमन्नारायण कैङ्कर्यरूपं कन्यादानम् अहं करिष्ये. ॐ हिरण्यगर्भः समवर्तताग्रयभूतस्य जातः पतिरेकासेत सदा भारपृथिवेन्द्यामृते भाङ्गर्षै देवाय हविषा विधेम. आचार्य श्रीहस्तेन कारयिष्ये. नमः
पुण्डरीकाक्ष नारायण जगन्नय अभिराम शरीरे सा पीताम्बर समुज्ज्वल क्षीरसागर सम्भूता पादयादादिसोदरे सर्वलक्षण सम्पन्नां सर्वाभरणभूषिता महालक्ष्मीनां गण्यां तुभ्यं दास्यामि विष्णवे गृहाणजगदां योगक्षेमाय पुरुषोत्तमा कन्याहस्तौदकपूर्वकं श्री प्रसन्न वेंकटेश्वर स्वामिनः वरदाभयस्य लभ्यात् तदः गोदानम् गवामङ्गेषु तिष्ठन्ति भुवनानि चतुर्दश यस्मादस्याः प्रदाने राधस्यां बिम्बयत्समे अग्रे చెప్పండమ్మా गोदानेन प्रसन्ना गणेश्वर स्वामी प्रियता सर्वभस्याश्रिया भूमिः वराहेन समुद्भूता यस्मादधाने राधस्यां विप्रयत्समे अनेन भूदानेन श्रीप्रसन्ना वेङ्कटेश्वर स्वामी प्रियता हिरण्यगर्भगर्भस्थं हेमवीरं विभावस अनंत पुण्यफलम् वदस्यान्तिं प्रयच्छमि अनेन हिरण्यदानेन श्रीप्रसन्ना वेङ्कटेश्वर स्वामी प्रियता सालग्रामशिलाचक्रे भुवनानि चतुर्दश यस्मादस्याः प्रदाने राधस्यान्तिं प्रयच्छमि अनेन सालग्रामदानेन प्रसन्ना वेङ्कटेश्वर स्वामी प्रियता प्रसन्ना वेङ्कटेश्वर स्वामी प्रियता Swami is bringing the plate, both of you together. After the coconut, first coconut is this. Om Hiranyagarbha Samavartanagrhe Bhudasya Jatah Padera कष्टादि सहस्राणां विशुहृदयवत्यानां समस्त जगदाधार महामण्डूककूर्म यज्ञ वराह शेष पृथ्वीनां समस्त मंगलालंकृता सकल कल्याण लक्षण लक्ष्मी समेतस्य सिंह चक्र गदा शार्ङ्गायुधरस्य श्रीवत्स कौस्तुभ लक्ष्मी मनोहर वक्षस्थलस्य तिथिवार नक्षत्र मुहूर्त लग्न होरास्ये नाम त्रिंशदिंशकानां अनुकूलाः स्वस्ति सर्वे ग्रहाः शुभ एकादशाः वरदाः सुप्रसन्नाः भवन्तु। ओम अक्षर प्रार्थन प्रियमेदासो अक्षरा अर्चम पुत्रका उदरं विष्णुर्क्षता अक्षर प्रार्थता ओम महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् गोविंद ओम ध्रुवं देवाजावरुणां ध्रुवं देवा
बृहस्पतिः ध्रुवन्धयन्त्रश्चाग्निश्च राष्ट्रम् धारयता ध्रुवाम् ॐ ध्रुवम् देवायावरुणा ध्रुवम् देवो बृहस्पतिः ध्रुवम् दयन्द्रश्चाग्निश्च राष्ट्रम् धारयता ध्रुवाम् गोविन्द वेङ्कटेश भगवानो की श्रीनिवास भगवानो की लक्ष्मी मैया की पुनः प्राणानायम्या सेवं गुरुविशेषायाम् अस्यां शुभतिथौ श्री भुलिला समेत श्री प्रसन्न वेंकटेश्वर स्वामिनः मासकल्याण महोत्सवाराधनकर्मणे मांगल्य पूजां च करिष्ये इति संकल्प्य ओम मांगल्य देवतायै ओम श्रीं श्रियै नमः ओम श्रीं ह्रीं क्लीं ऐं कमले कमलालये प्रसीद सकल सौभाग्यं देहि देहि ओम श्रीं ह्रीं क्लीं ऐं नमस्ते महालक्ष्मी नमः ध्यायामि ध्याने आवाहयामि आवाहयाभ्यो नमः प्रणामः स्वागता प्रतिमा स्थापना भृगीर्मुद्रा प्रदर्शा हृदयाय नमः हृदये स्वाहा जिगाय वरदाय नेत्राभ्यां षड अस्त्राय फट् अस्तयोः अर्घ्यं समर्पयामि आदयोः पाद्यं समर्पयामि मुखे आचमनं समर्पयामि औपचारिक स्नानं समर्पयामि ओम नारायणाभिमतानरूपस्वरूप रूप गुणविभव ऐश्वर्य शीला गणपतिकाभिजया असंख्येय कल्याण गुणगण पद्मवनालयां भगवतीं श्रियं देवीं विद्यापायिनीं निरवध्यां देवदेव दिव्यमयीं अखिलजगन्मातरम् अस्मन्मातरम् अशरण्य शरण्याम् अनन्य शरणः शरणमहं प्रपद्ये पद्मकरां प्रसन्नवदनां सौभाग्यां भाग्यदां हस्ताभ्यामभयप्रदां मणिगणेन नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिः ब्रह्मादिविसेवितां पार्श्वेवं गणशङ्खपद्मनिधिः युक्तां सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलकरां शुकमलभाय शोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतियै प्रसीद मह्यं प्रकृतिं विगतं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिर्नमामि परमात्मिकां वासं पद्मालयां पद्मां सुजिं स्वाहां सुधां सुधां धन्याभिर्मयीं लक्ष्मीं विद्याभीष्टां विभावरीम् अतिरिञ्जतिरिं देवतां वसुधां वसुधारिणीं नमामि कमलाङ्कान्तां क्षमां क्षीरोदसम्भवां अनुग्रहपरां वृद्धिं मनघां हरिवल्लभाम् अधोगाममृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मनाभा पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां मृगादाभिमुखीं प्रभा नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरां आह्लादरणीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं तुष्टिं दारिद्र्यनाशिनीं क्षीरपुष्करणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वलयां रारोहां यशस्विनीं वसुन्धरामुदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रेणसौम्यां शुभप्रदां तथेश्वरतानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयाञ्जया नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं शिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रावतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दगणाक्षरभ्रविभव ब्रह्मेन्द्रगङ्गाधरां त्वां
भाग्यकुरुम्बिनीं सरसिजां वन्दे मुकुन्दप्रिया मातर्नमामि कमले कमलायताक्षि श्रीविष्णुहृत्कमलवासिनि विश्वमातः श्रीवासुदे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं नमतां शरण्ये। ॐ श्रीं ह्रीं क्लीं ऐं कमले कमलालये प्रसीद प्रसीदा सकलसौभाग्यं देहि देहि। ॐ श्रीं ह्रीं क्लीं ऐं जगत्प्रदात्रे महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं क्लीं ऐं कमले कमलालये प्रसीद प्रसीदा सकलसौभाग्यं देहि देहि। ॐ श्रीं ह्रीं क्लीं ऐं जगत्प्रदात्रे महालक्ष्म्यै नमः। ॐ श्रीं ह्रीं क्लीं ऐं कमले कमलालये प्रसीद प्रसीदा सकलसौभाग्यं देहि देहि। ॐ श्रीं ह्रीं क्लीं ऐं जगत्प्रदात्रे महालक्ष्म्यै नमः। अनाप्रबलपत्र पुष्पाञ्जलिं समर्पयामि धूपमाघ्रापयामि ॐ मूर्धानं सुवर्धं हृदयामि कविगं सम्राजवरेन्द्रानामसन्नामात्रं देवाः साक्षात् प्रत्यक्षदीपं सन्दर्शयामि धूपदीपान्तरं शुद्धा आचमनीयं समर्पयामि नैवेद्यं समर्पयामि। प्रोक्ष्या परिशिष्या शोषणादाहना प्लवनासुरभवत्रया अमृतं देवस्य त्वा सविदप्रथवे स्तुनानुबाहुभ्यां भूष्णास्ताभ्या मध्ये मध्ये पानीयं समर्पयामि उत्तराभूषं समर्पयामि हस्तप्रक्षां समर्पयामि पादप्रक्षां समर्पयामि ताम्बूलं समर्पयामि मङ्गलनीराजनदीपं सन्दर्शयामि। उल्लासवल्लविदबालसप्तलोके निर्वाहघोरयतनेम गणाक्षलीला श्रीरङ्गहर्म्यलमङ्गलदीपरेखा श्रीरङ्गराजमहिषीं श्रियमाश्रियामः कलाशास्त्रमुदैर्मुदाचार्यपुरोगमै सर्वैश्चपूर्वैराचार्यैः सत्कृतायास्तु मङ्गलम् गोविन्द अनयाध्यानावाहनादिशुभमुदर्दयावाय देवताभ्यो नमः। सुप्रीताः सुप्रसन्नाः वरदा भवन्तु। మాంగళ్య ధారణ అవుతుంది, అందరూ కూడా సేవించండి. గోవింద క్షీరోధమదనాయాసే బలరూపే మదద్విషః నమశ్చంద్ర సహోదర్యే నమస్తే మృతయోనయే సముద్రదనయే మాతృలక్ష్మీస్తాం ప్రార్థయామ్యహం మాంగళ్యసూత్రం దేవేన యుష్మత్కంఠసమర్పణే क्षीरोधमदनायासे फलरूपे मदद्विषः नमश्चन्द्र सहोदर्यै नमस्ते हृदयोनये समुद्रदनये मातृलक्ष्मीस्तां प्रार्थयाम्यहं माङ्गल्यसूत्रं देवेन युष्मत्कण्ठसमर्पणे गोविन्द गोविन्द। ॐ नभस्यान्तिरस्तु तुष्टिरस्तु पुष्टिरस्तु वृद्धिरस्तु अविघ्नमस्तु आयुष्यमस्तु धनधान्यसमृद्धिरस्तु। ॐ प्रजामेकामस्तमृद्ध्यतां गोविन्द। ॐ प्रजामेकामस्तमृद्ध्यताम्। ॐ अथ स्यान्तिरस्तु तुष्टिरस्तु पुष्टिरस्तु वृद्धिरस्तु अविघ्नमस्तु आयुष्यमस्तु
आरोग्यमस्तु सर्वे जनाः सुखिनो भवन्तु गोविन्द ॐ श्रियामे कामः समृद्ध्यताम् ॐ मधस्यां धीरस्तु पुष्टिरस्तु पुष्टिरस्तु वृद्धिरस्तु अविघ्नमस्तु आयुष्यमस्तु आरोग्यमस्तु धनधान्यवृद्धिरस्तु सर्वे जनाः सुखिनो भवन्तु ॐ यज्ञामे कामः समृद्ध्यताम् गोविन्द ॐ मधस्यां धीरस्तु पुष्टिरस्तु पुष्टिरस्तु वृद्धिरस्तु अविघ्नमस्तु आयुष्यमस्तु आरोग्यमस्तु धनधान्यवृद्धिरस्तु सर्वे जनाः सुखिनो भवन्तु गोविन्द ॐ पशो मे कामः समृद्ध्यताम् ॐ पशवो मे कामः समृद्ध्यताम् गोविन्द ఏడుకొండలవాడ వెంకటరమణ గోవింద రక్షక గోవింద వెంకటేశ భగవానుకి లక్ష్మీ మయ్యాకి జై శ్రీమన్నారాయణ. ನಾವು ಇಲ್ಲುದ ನಿವೇದನ ಇಲ್ಲೇ ಕೆಲ್ಲುದ ನಾಮ ಸಂಕೀರ್ತನ దాని విధాలుగా మంగళశాస్త్రం कमलापति मुख कमल कमल हित कमल प्रिया कमल क्षणा कमलापति मुख कमल कमल हित कमल प्रिया कमल क्षणा कमला श्रीमन्नारायण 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 श्रीपादमे शरणं परमयोगी बना भगते श्री परम पुरुष परापरा परमयोगी जन भगते श्री परम पुरुष परापरा परमात्मा नारायण श्रीमन्नारायण श्रीमन्नारायण श्रीपादमे शरणं शरणं पिता रावम्म तल्ली रावम्मा श्री महालक्ष्मी रावम्मा
సౌభాగ్యలక్ష్మి సిరులను ఇచ్చే శ్రీలక్ష్మి పాలాభిషేకం దేవికే పుష్పాభిషేకం దేవికే పంచామృతాలు దేవికే కన్నుల పండుగ మనకేలే మమ్ము కాపాడు మాయమ్మ మమ్ము కరుణించు మాయమ్మ మమ్ము దీవించు మాయమ్మ రావమ్మ తల్లి రావమ్మ శ్రీ మహాలక్ష్మి రావమ్మ నిరంగేశాయ మంగళం శ్రియకాంతాయ కళ్యాణభయేర్భయేర్ధన శ్రీవేంకటనివాసాయ శ్రీనివాసాయ మంగళం అష్టస్త్రే వాసనా వాసుదారవే శ్రియప్రణాథాయ దేవరాజాయ మంగళం అమరావతస్తూరి గర్భమాంగవక్షవే యదావాసాయ సంపత్పత్రాయ మంగళం నీలాగ్రవాసాయ నిత్యాయ వివాత్మనకరా ప్రాణనాథాయ శ్రీజగన్నాథాయ మంగళం స్వోత్కృష్టమాలిగా బంధగంధవంతర్విష్ణవే కృష్ణజోత్పలరాయ గోదాయే నిత్యమంగళం శ్రీనగర్యాం మహావర్యాం నామలే శ్రీవిమృణేవలలాం దేశలోకాయ మంగళం దేశవాసంజనాథోగా శ్రీపదర్యవిధాత్తుకై సుదర్వాయ మహాప్రాజ్ఞే భాష్యగాదాయ మంగళం సుధాగోదావదీర్ణాయ దోషిదాగరసోదయే సంధ్యజామాత్రణయ శేషాంధ్రాయాస్తమంగళం మంగళాశాస్త్రమునేర్వదాచార్యపురోగమైః సర్వైస్తమూర్వైరాచార్యైః సత్రదాయాస్తు మంగళం గోవింద హరి ఓం విష్ణు పరమం పదం సదా నశ్యంతి సూరయః దివేవ చక్షురాదదం తద్విప్రాసోపన్యమాయాగృవాన్ సస్సవిందద విష్ణారయః పారమం పదం హర్యాప్యానందరాయ సర్వస్వామోదరాత్రవత్తమహం భోరిదర్భస్యాప్యే సర్వమేవ వేదాప్రాత సర్వం జయతే ఓం నారాయణాయ విద్మహే వాసుదేవాయ ధీమహి ఓం మహాదేవ్యై చ విద్మహే విష్ణుపత్న్యై చ ధీమహి ఓం నిరంజనాయ విద్మహే నిరాభాసాయ ధీమహి ఓం వజ్రణఘాయ విద్మహే ధీష్ణదగ్రష్టాయ ధీమహి ఓం వాగీశ్వరాయ విద్మహే హయగ్రీవాయ ధీమహి ఓం దాశరథాయ విద్మహే సీతావల్లభాయ ధీమహి ఓం ఆంజనేయాయ విద్మహే వాయుపుత్రాయ ధీమహి ఓం సదర్శనాయ విద్మహే మహాజ్వాలాయ ధీమహి దేవదేవోత్తమస్యానందరం దభవస్తు దేవ్యాః అనంతరం దభవస్తు సర్వే జనాః సుఖినో భవంతు సవేతరులాయ్ అగలగిల్లే నిలయమెంద్ర అలర్మేలమంగియై మార్బా విహరల్ మువరాయ మగమోన్నుడయ ఎన్నయ్యాల్ వానే அகலகில்லே நிறையமென்று அலர்மேல் மங்கியரை மார்பான் நிகரில் புகழாய மகமோன் நுழையா என்னையால் வானே கணங்கள் விரும்பும் திருவேங்கடத்தானே புகழில்லாரையே உன்னடிக்கே மறந்து புகுந்தேனே அடிக்கிய மறந்து புகுந்த அடியேர் வாட்பின் என்னல் வரக்கம் அடிக்கேரில்லா புறவானை பரணக்குருகோர் சிறுபோ பண்ண அடைக்கிய மறந்து புகுந்த அடையேர் வாட்பின் என்னல் வரக்கம் அடிக்கேரில்லா பெருமானை பரணக்குருகோர் சிறுபோ பண்ண பிரிவேங்கடத்தக்கிவபத்தம் பிடித்தார் பிடித்தார் வீட்டிறந்த பிரியவானந்திலாவரே பல்லாண்ட பல்லாண்ட பல்லாயிரத்தாண்ட பலகோடி நூறாயிரம் மல்லாண்ட விண்டால் மனிதன்னா பொன்சேவன சிற்பதிரக்காப்ப அடியாவாரம் நின்றாடாம் திருவெண்ணையாயிரம் பல்லாண்ட வடிவாயனின் வளமார்பினில்
நீண்டமங்கையும் வல்லாண்ட வடிவார சோதிவனத்திரையும் சிவகாரியம் வல்லாண்ட அடைவார் பக்கமுழங்கம் அப்பாண்ட சின்னியமம் சர்வதேசகாலே சவ்யாஹரமராக்கிரம ராமானுஜாய வித்யாஸ்வாஹரமஜ்வலா நிகந்தவ்யாபினே பூய சாஹி லோகஹிதைஷினே శ్రీమన్న శ్రీరంగస్యమనోద్రవారుణం సంవర్ధయ శ్రీమన్న శ్రీరంగస్యమనోద్రవారుణం సంవర్ధయ నమః శ్రీశైలనాథాయ కుంతీనగర్గన్మనే ప్రదాదరభోరమప్రాప్య నైంకర్యసాలినే శ్రీశైలేశుయాపాత్రం దీభక్త్యాదిగుణార్ణవ ఇదేంద్రప్రవణం వందే రంజజామాతరం మునే వారువాయ్ మునే పిల్లై మానవారువాడం మనవాల మామని వందార్యవన్ மாறந்திருவாய் உடற்பரமை மனரத்தார் கணவரைக்கும் சேர சுயநாமரை தாரி நைவாடியே சிலைவாழ்கணாபிவாடியே யமார் பந்திரோலம் வாடியே சுந்தரத்திரத்தோடு நைவாடியே மையமேந்திய முக்காலும் வாடியே பிரணயமுங்கிய கண்ணினை வாடியே விதான மனவால மாமரி பந்திவார்கள் வாடியே அடியார்கள் வாரங்கர்கள் வாழ இடகோபம் தந்த அன்னோரும் வாழ கடல் சுரந்த மன்னரகம் வாழ மனவால மாமனியே என்னவனோத்தாண்டரும் ஸ்ரீமதேரம் ஜயாவாத்ரகுணேந்திராய மகாத்மனே ஸ்ரீரங்கவாசினே பூயாத் நித்யஸ்ரீர் நித்யமங்கலம் ஓம் அஸ்மன் குருभ्यो நமः ஜெய ஸ்ரீமன்னாராயண. శ్రీమన్నారాయణ. ఈరోజు మహాప్రసాదాన్ని సమర్పించిన వారు పుట్టికం సత్యనారాయణ గారు, వాసవి గారు దంపతులు. అలాగే విధంగా కూర్చున్న వాళ్ళకి వేద ఆశీర్వచనం చేస్తున్నాం. ఓం యోవైతాం బ్రహ్మణో వేదామృతేనామృతాంబురీం తస్మై బ్రహ్మజ బ్రహ్మాచ యః కీర్తిం ప్రజాం దదః భాగవేయ ప్రణయతే ब्राह्मण आयुषे यरुद्धरेत ब्राह्मणा वै सर्वापि देवताः सर्वाभिरेवैनं देवताभिरुद्धरते यावतीर्वै देवतास्ता सर्व वेदविधि ब्राह्मणे वशन्ते तस्मात् ब्राह्मणेभ्यो वेदविभ्यो दिवे दिवे नमस्कुर्यानाशीलङ्गीर्तये देव देवदेवताः प्रीणाति वृषशैलादित एव दैवतन्नः वृषभाद्रेश्वर एव दैवतन्नः मणिशैलाधिप एव दैवतन्नः भगवान् वेङ्कट एव नः श्रीश्रीनिवासः परदैवतन्नः श्रीश्रीनिवासः परमन्दरन्नः श्रीश्रीनिवासः कुलदैवतन्नः श्रीश्रीनिवासः परमागतृणः वक्त्राब्जे भाग्यलक्ष्मीः करदलकमले सर्वदा दानलक्ष्मीः दोर्दण्डे वीरलक्ष्मीः हृदय सरसिजेर्बोधकारुण्यलक्ष्मीः खड्गाग्रे सौर्यलक्ष्मीः निखिलगुणगणाडम्बरे कीर्धलक्ष्मीः सर्वाङ्गे सौम्ये मयत विजयतां सर्वसाम्राज्यलक्ष्मीः शतमानं भवति शतायः पुरुषश्चतेन्द्रिय शेवेन्द्रिये प्रतिष्ठति सर्वे जनाः सुखिनो भवन्तु।
बोल लक्ष्मी नारायण भगवान की, राधा कृष्ण भगवान की, वेंकटेश भगवान की, लक्ष्मी मैया की, श्री रामचंद्र की, सीता मैया की, लक्ष्मण स्वामी की, पवन सुत वीर हनुमान की, सुदर्शन भगवान की, जय स्वामी जी महाराज की। जय श्रीमन्नारायण, जय श्रीमन्नारायण। Deshman and all of you come in your line, have the darshan and take the Tirtham and Prasadam. ఛానల్ని షేర్ చేసి సబ్స్క్రైబ్ చేయండి.